दशमस्कन्धः अथाष्टाशीतितमोऽध्यायः 88th chapter रागं माण्डु। राजोवाच देवासुरमनुष्येषु ये भजन्ति अशिवं शिवं प्रायस्ते धनिनो भोजा न तु लक्ष्म्याः पतिं हरिम् एतद्वेदितुमिच्छामः सन्देहोऽत्र महान् हिनः विरुद्धशीलयो बभ्रोः विरुद्धा भजतां गतिः। श्रीशुक उवाच शिवशक्तियुतिष्षष्पदे त्रिलिङ्गो गुणसंवृतः वैकारिकस्तैजसश्च तामसश्चेत्यहं त्रिधा ततो विकाराभवन् षोडशामीषु कञ्चन उपधावन् विभूतीनां सर्वासामष्टुते गतिम् अर्हि निर्गुणः साक्षात् पुरुषः प्रकृतेः परः स सर्वदृग्उपदृष्टा तं भजन् निर्गुणो भवेत् निवृत्तेषु अश्वमेधेषु राजायुष्मत्पितामहः शृण्वन् भगवतो धर्मान् अपृच्छत् इदमच्युतम् स भगवान् तस्मै प्रीतः शुश्रूषवे प्रभुः क्रीडामि श्रेयसार्थाय योऽवतीर्णो यदो आकुले। श्रीभगवानुवाच यस्याहम् अनुगृह्णामि हरिष्ये तद्धनं शनैः ततो धनं त्यजन्त्यस्य स्वजना दुःखदुःखितम् स यदा विदतोद्योगो निर्विन्नस्य धनेहया मत्परे कृतमैत्रस्य करिष्ये मदनुग्रहम् तद्ब्रह्म परमं सूक्ष्मं चिन्मात्रं सदनन्तकम् अतो मां सुदुराराध्यं विद्वान्यान् भजते जनः ततस्त्राशुतोषेभ्यो लब्धराजश्रियो ददाः मत्ता प्रमत्ता वरदान् विस्मरन्ति अवजानते। श्रीशुकोवाच शापप्रसादयोरीशा ब्रह्म विष्णु शिवादयः सद्यः शापप्रसादोऽङ्ग शिवो ब्रह्मा न चाच्युतः अत्र च उदाहरन्तीमम् इतिहासं पुरातनं नृकासुराय गिरिशो वरं दत्त्वापसङ्कटम् नृकोणामासुरः पुत्रः शकुने पति नारदं दृष्ट्वा शुतोषं पप्रच्छ देवेषु अतिषु दुर्मतिः साह देवं गिरिशम् उपादामाशु सिद्ध्यसे यो अल्पाभ्यां गुणदोषाभ्याम् आशु दुष्यति कुप्यते दशास्य बालयो स्तुष्टः स्तुवतोर्वन्दिनोरिव ऐश्वर्यमतुलं दत्त्वा तत आपसु सङ्कटम् इत्यादिष्टः रमसुर उपादावत् स्फुटः केदार आत्मक्रव्येण जिह्वानोऽग्निमुखं मरम् देवोपलब्धिमप्राप्य निर्वेदात् सप्तमे हने शिरोवृश्चत्स्पतिना तत्तीर्थः किन्नमूर्धजम् तदा महाकारुणिकः स दुर्जटिः यदा वयं चाग्निविमोदितो नलात् निगृह्य दोर्भ्यां भुजयोर्न्यवारयत् तत्स्पर्शनात् भूय उपस्कृताकृतिः तमाह चाङ्गालमलं गृणीष्व मे यथा विकामं वितरामि ते वरम् प्रियेय तोयेन नृणां प्रपद्यताम् अहो त्वयात्मा विषमर्ध्यते देवं समुद्रे पापीयान् वरं भूतमयावहम् यस्य करं शीर्ष्णे दास्ये स प्रियतामिते तच्छुत्वा भगवान् रुद्रः दुर्मना इव भारत ओम इति प्रहसन् तस्मै तदेहेरमृतं यदा इत्युक्तस्तु असुरो नूनं गौरी हरणमालालसः स तद्वर परीक्षार्थं शम्भोर्मूर्तिकिरासुरः स्वहस्तं दातुमारेभे सोऽबिभ्यत्वकृतान् शिवः तेनोपसृष्टः सन्त्रस्तः पराधावन् स वेपतुः यावदन्तं दिवो भूमेः काष्ठानामुदगाद्दुदक् अजानन्तः प्रतिविधिं तुष्टिमासं सुरेश्वरः ततो वैकुण्ठमगमत् भास्वरं तमसः परं यत्र नारायणः साक्षात् न्यासिनां परमागतिः शान्तानां यतो नावर्तते गतः तं तदा व्यसनं दृष्ट्वा भगवान् ऋषिनार्दनः दूरात् प्रत्युदयात् भूत्वा वटुको योगमायया मेकराजिनदण्डाक्षैः तेजसाग्निदिवज्ज्वलन् अभिवादयामास च तं कुशपाणिर्विनीतवत्। श्रीभगवानुवाच शाकुने भवान्यक्तं शान्तं किं दूरमागतः क्षणं विश्रम्यतां पुंस आत्मायं सर्वकामदुःख यदि न श्रवणायालं युष्पद्यवसितं विभो भन्यतां प्रांशः पुंभिः तदै स्वार्थान् समीहते। श्रीशुको उवाच एवं भगवताभिष्टः वचसामृतवर्षिणा गतक्लमो ब्रवीत्तस्मै यदा पूर्वमनुष्ठितम्। श्रीभगवानुवाच एवं चेतर्हि तद्वाक्यं
न वयं श्रद्धधीमहि यो दक्षशापात् पैशाच्यं प्रातः प्रेत पिशाचराट यदि वस्तत्र विश्रम्भो दानवेन्द्र जगद्गुरो तर्यङ्गाशु स्पशिरसि हस्तन्यस्य प्रतीयता यद्ये असत्यं वचः शम्भोः कथञ्चित् दानवर्षभ तदैनं जख्य सद्वाचं नयत्वक्तामृतं पुनः इत्थं भगवतश्चित्रैः वचो विस्तसुपेशलैः भिन्नदैर्विस्मृतः शीर्ष्णे स्वहस्तं कुमतिर्व्यदात् अदापदद्भिन्नशिरा वज्रागतैव क्षणात् जयशब्दो नमः शब्दः साधुशब्दो भवद्दिवे मुमुचुः पुष्पवर्षाणि हते पापे वृकासुरे देवर्षि पितृगन्धर्वा मोचितः सङ्कटान् शिवः मुक्तं गिरिशमभ्याह भगवान् पुरुषोत्तमः अहो देव महादेव पापोऽयं स्वेन पाप्मना हदः को नु महत्स्वीश जन्तुर्वै कृतकिल्बिषः क्षेमी स्यात् किमु विश्वेश्वे कृतागस्को जगद्गुरु ये एवम् अव्याकृतशक्तुदन्वतः परस्य साक्षात् परमात्मनो हरेः किरीत्रमोक्षं गतये शृणोति वा विमुच्यते संसिद्धिस्तदारिभिः इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे उत्तरार्धे रुद्रमोक्षणं नाम अष्टाशीतितमोऽध्यायः। श्रीहरये नमः गोपिका जीवनस्मरणं गोविन्दा गोविन्द। प्रेमिकेन्द्र सद्गुरुनाथ महाराज की जय।